అప్పులు తగ్గటానికి ఆర్థిక పురోగతికి చాలా ఉత్తమమైనటువంటి సాధన ఒకటి మన పెద్దలు చెప్తారు అందులో ముఖ్యమైనటువంటిది ప్రతి మంగళవారము రుణ విమోచన అంగారక స్తోత్రము మీ ఓపికా తీరిక ఆసక్తిని బట్టి మూడు ఐదు ఏడు తొమ్మిది పదకొండు సార్లు పారాయణ చేయటం ఇష్ట నైవేద్యం అంగారకుడికి ఖర్జూరాలు నివేదించటం ద్వారా అప్పులు తగ్గుతాయి అట్లాగే ఆర్థిక పురోగతి సాధించవచ్చు కుజ స్తోత్రం धीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् द ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत् ब्रह्मोवाच वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम् अस्य श्री अङ्गारकस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुपचन्दः अङ्गारको देवतामम ऋणविमोचनार्थे जपे विनियोगः ध्यानम् रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः अधस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहत्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायीकृपाकरः धर्मराजः कुजो भौमौ भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहरकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः ग्रहपूजश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यसंशयं रक्तपुष्पैश्च गधैश्च दीपदूपादिभिस्तथा मङ्गलं पुजायित्वा तु हनि सर्वदा ऋणरेखाः कर्तव्याः तदग्रतः सप्तविंशतिनामानि पठित्वा तु तं दिदिके तास्य प्रमार्थयेत्पच्य द्वामपादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहिनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनर्जिता जगत्कीर्ति भूमिपुत्रेण शाश्वती सत्रवश्च हतायेन भौमेन महितात्मना न प्रीयतां तु भौमौध्यतुष्टो भूयात् सदा मम मूलमन्त्रः अङ्गारकमहीपुत्र भगवन्भक्तवत्सल नमोऽस्तु ते ममाशेषणमासु विमोचयः अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वाम् प्रपन्नोऽस्मि ग्रहणार्घ्यं नमोऽस्तु ते इति ऋणविमोचन अङ्गारकस्तोत्रं सम्पूर्णम् ॐ महीषुताय नमः ॐ महाभागाय नमः ॐ मङ्गलाय नमः ॐ मङ्गलप्रदाय नमः ॐ महावीराय नमः ॐ महासूराय नमः ॐ महाबलपराक्रमाय नमः ॐ महारौद्राय नमः ॐ महाभद्राय नमः ॐ माननीयाय नमः ॐ दयाकराय नमः ॐ मानदाय नमः ॐ ममर्षणाय नमः ॐ क्रूराय नमः ॐ तापपापविवर्जिताय नमः ॐ सुप्रतीपाय नमः ॐ सुतां सुताम्राक्षाय नमः ॐ सुब्रह्मण्याय नमः ॐ सुखप्रदाय नमः क्रस्तम्भादिगमनाय नमः ॐ वरिण्याय नमः ॐ वरदाय नमः ॐ सुखिने नमः ॐ वीरभद्राय नमः ॐ विरूपाक्षाय नमः ॐ विदूरस्ताय नमः ॐ विभावसवे चक्रसञ्चारिणी नमः ॐ क्षत्रपाय नमः ॐ क्षत्रवर्जिताय नमः ॐ क्षयवृद्धिविनिर्मुक्ताय नमः क्षमायुक्ताय नमः ॐ विचक्षणाय नमः ॐ अक्षीणफलदाय नमः ॐ मक्षुर्गोचराय नमः चक्षुर्गोचराय नमः ॐ सुभलक्षणाय नमः ॐ वीतरागाय नमः ॐ वीतभयाय नमः वराय नमः ॐ विश्वकारणाय नमः ॐ नक्षत्ररासि संचाराय नमः ॐ नानाभयनिकृन्तनाय नमः ॐ य नमः ॐ दयासाराय नमः ॐ कनकनकभूषणाय नमः ॐ भयघ्नाय नमः ॐ भव्यफलदाय नमः ॐ भक्ताभयवरप्रदाय नमः ॐ नमः ॐ शिमोपेताय नमः ॐ शरणागतपोषकाय नमः ॐ साहसाय नमः ॐ सद्गुणाय नमः ॐ अध्यक्षाय नमः ॐ साधवे नमः ॐ समरदुर्जयाय नमः ॐ दुष्टदूराय नमः ॐ सिष्ठपूज्याय नमः ॐ सर्वकष्टनिवारकाय नमः ॐ दुश्चेष्ठवारकाय नमः ॐ दुःखभञ्जनाय नमः ॐ दुर्धराय नमः दुःस्वप्नहन्त्रे ॐ दुर्धर्षाय नमः ॐ दुष्टगर्वविमोचकाय नमः रद्वाजकुलोद्भूताय नमः ॐ भूसुताय नमः ॐ भव्यभूषणाय नमः ॐ रक्ताम्बराय नमः ं नमः ॐ भक्तपालनतत्पराय नमः ॐ चतुर्भुजाय नमः ॐ गदाधारिणी नमः ॐ मेषवाहाय नमः ॐ अमितासनाय नमः ॐ शक्तिशूलधराय नमः ॐ शक्ताय नमः ॐ शस्त्रविद्याविशारदाय नमः ॐ तार्किकाय नमः ॐ तामसाधाराय नमः ॐ तपस्विनी नमः ताम्रलोचनाय नमः ॐ तप्तकाञ्चनसङ्काशाय नमः ॐ रक्तकिञ्जल्कसन्निभाय नमः ॐ गोत्राधिदेवाय नमः गोमध्यचराय नमः ॐ गुणविभूषणाय नमः ॐ असृजे नमः ॐ मङ्गारकाय नमः अवन्तिदेशाधीशाय नमः ॐ जनार्दनाय नमः ॐ सूर्ययाम्यप्रदेशस्थाय नमः ॐ यौवनाय नमः ं याम्यतिज्मकाय नमः ॐ त्रिकोणमण्डलगताय नमः ॐ त्रिदशाधिपसन्नुताय नमः ॐ सुचये नमः ॐ शुचिकराय नमः ॐ शूराय नमः ॐ शचिस्याय नमः ॐ सुभावहाय नमः ेषवृच्छिकराशीषाय नमः ॐ मेधाविने ॐ मितभाषणाय नमः ॐ सुखप्रदाय नमः रूपाक्षाय नमः ॐ सर्वाभीष्टफलप्रदाय नमः हे स्वामिनाथ करुणाकरदीनबम्भो श्रीपार्वतीशमुखपङ्कज पद्मवम्भो ಶ್ರೀ ಶಾದಿ ಪೂಜಿತ ಶ್ರೀಶಾಲಿ ಪದ್ಮ ವಲ್ಲಿ ಸನಾಥ ಮೇಹೀ ಕರವಲಂಬ ದೇವ ದೇವಗಣಾಧಿ ದೇವೇಂದ್ರ ವಂದ್ಯ ಮೃದು ಪಂಕಜ ಮಂಜುಪಾದ ಶಿ ನಾರದ ಮುನೀಂದ್ರ ಸುಹೀತ ಈ ವಲ್ಲಿ ಸನಾಥ ಮೇಹೀ करावलमनम् नित्यान्नदान निरता किल रोगहारी तस्मात् प्रदान परिपूरितभक्तकाम श्रुत्यागम निजस्वरूपा वल्ली सनाथ मम देही క్రౌంచాసు్ర పరిఖండన శక్తి శూల శ్రీ పాశస్ పరిమతివ్య పాండీశ్రుతిఖీంద్రవాహ వల్లీ సనాథ మమే కరావలమ దేవాదిదేవరథ మండలమద్యవే ేంద్ర పీఠ నగరం శూరం నిహత్య సురకోటిరీడ్యమానా వల్ల సనాథ మమేహ కరవలం హారాదిరత్న మనియు కిరీటారేయూరకుండల రసత్కాభిరామ ీర తారక జయా మర వృందనాథ మమే కరావలంబం పంచాక్షరాదిమనుమంత్రితాంగతోయ పంచామృత ప్రముదితేంద్రముఖైర్ముంద్రై పట్టిషిక్తరియుక్త పర సనాథ వల్లీ సనాథ మమ దేహీ करावलंबम् श्री कार्तिकेय करुणा अमृत पूर्ण दृष्ट्या कामादि रोग कलुषि कृत दृष्ट तु मामव कलाधर कांति कांत्या वल्ली सनाथ मम देही करावलंबम् सुब्रह्मण्य करावलंबम् पुण्यं ये पठन्ति द्विजोत्तमः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातुरुत्थाय यः पटे कोटिजन्म कृतं पापं दक्षणादेवनस्य